च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखाम् त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधराम् पीताम्बरधरां देवीं नानालङ्कारभूषिताम् तेजः पुञ्जधरां श्रेष्ठां ध्यायाद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययम् विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दिनी। तेजः प्रकाशिनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी। आकार ब्रह्मरूपेण ओङ्कारं विष्णुमव्ययम् सिद्धिलक्ष्मी परालक्ष्मी लक्ष्म्यलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभम् तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके। प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी। पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी। नवमे खड्गत्रिशूले दशमे देवदेवता। एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः। सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्धकम् पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःखदरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीमप्रुतः पुत्रमुत्तमम् धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्वव्याधिनिपातके। राजद्वारे महाघोरे सङ्ग्रामे रिपुसङ्कटे। सभास्थाने श्मशाने च कारागे हारिबन्धने। अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणमा। स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे। श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते। शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले। सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखाम् त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधराम् पीताम्बरधरां देवीं नानालङ्कारभूषिताम् तेजः पुञ्जधरां श्रेष्ठां ध्यायाद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययम् विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओङ्कारं विष्णुमव्ययम् सिद्धिलक्ष्मी परालक्ष्मी लक्ष्म्यलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभम् तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कार परमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके। प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूले दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्धकम् पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःखदरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीमप्रुतः पुत्रमुत्तमम् धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे सङ्ग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागे हारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणमा स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरां श्रेष्ठां ध्यायाद्बालकुमारिकाम्। ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययम् विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओङ्कारं विष्णुमव्ययम् सिद्धिलक्ष्मी परालक्ष्मी लक्ष्म्यलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभम् तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके। प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी। पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी। नवमे खड्गत्रिशूले दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्धकम् पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः। ब्राह्मणाः क्लेशतो दुःखदरिद्राभयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीमप्रुतः पुत्रमुत्तमम् धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे सङ्ग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागे हारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणमा स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला।